उपयादानां सुदृशां कुसुमायुधबाणपात विवशानां अभिवांछितं विधातुं कृतमतिरपिता जगाथवाममिव गगनगतं मुनिनिवकं श्रावयितुं जगिथकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणीमेणीदृश परं दीना मामा करुणा सिन्धो परित्यजेत्यतिचिरं विलेपुस्ताः तासां हृदितैर्लभितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसल्सुन्दरयमुना तडान्तवीथीषु गोपीजनोत्तरीयैरापादितसंस्तरा न्यषीदस्त्वम् सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैस्त्वमङ्गनालोकमाकुली च कृशे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवशस्वान्दानां कान्दा सुभ्रुवामदधाः कन्दळितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोऽजं नन्दसुत त्वां त्रिजगत्सुन्दरमुपगुह्य नन्दिता बालाः विरहश्वङ्गारमयशृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयस्तत्र पुनः सङ्गमे विचित्रमिदम् राधातुङ्गपयोधरसाधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्।